श्रीमद् भगवद गीता अध्याय तीसरा। ओम श्री परमात्मने नमः। अथ तृतीयो अध्यायः। अर्जुन उवाच, जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन, तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामी श्रेणेव वाक्येन बुद्धिं मोहयसि वमे, तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयान्। श्री भगवान् उवाच, लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ, ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां। न कर्मणा मना नैष्कर्म्यं पुरुषोऽश्नुते, न च संन्यसना देव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्, कार्यते हवशः कर्म सर्वप्रकृतिजैर्गुणे। कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन्, इन्द्रियार्थान् विमूढात्मा मिथ्याचारस्य उच्यते। यस्वीन्द्रियाणि मनसा नियम्यारभते अर्जुन, कर्मेन्द्रियै कर्मयोगमसक्त सविशिष्यते। नियतं कुरु कर्मत्वं कर्मजायो ह्य कर्मणः, शरीरयात्रा पिचते न प्रसिद्येद कर्मणः। यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः, तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापति, अनेन प्रसविष्यद्व मेषवोऽस्तिष्ठकामधुक्, देवान् भावयतानेन ते देवा भावयन्तु वहा, परस्परं भावयन्त श्रेयपरमवाप्सत। इष्टान् भोगानि वो देवा दास्यन्ते यज्ञभावितः, तैर्दत्तान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः, भुज्यते ते त्वगं पापा ये पचन्त्यात्मकारणात्। अन्नाद्भवति भूतानि पर्जन्याद्दन्नसम्भव, यज्ञाद्भवति पर्जन्यो यज्ञकर्म समुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवं, तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति हया, अघायुरिन्द्रियारामो मोघं पार्थ स जीवति। यस्वात्ममतिरेव स्यात् दात्तकृष्णश्च मानवः, आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो नाकृतेनेह कश्चनः, न चास्य सर्वभूतेषु कश्चिदर्थ व्यपाश्रयः। तस्मादसक्त सततं कार्यं कर्म समाचर, असक्तो ह्याचरन् कर्म परमाप्नेति पुरुषः। कर्मण्येव हि संसिद्धिम् आसिता जनकादयः, लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठस्तत्तद्देवेतरो जनः, स यत्प्रमाणं कुरुते लोकस्तनुदवर्तते। न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चनः, नानवाप्तमवाप्तव्यं वर्तेव च कर्मणि। यदि हयं न वर्तेयं जातु कर्मण्यदन्त्रितः, मम वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः। उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं, संकरस्य च कर्तास्य उपहन्यामि मा प्रजा। सक्ता कर्मण्यद्विद्वांसो यथा कुर्वन्ति भारत, कुर्याद्विन्दांसता सक्तश्चिकीर्षुर्लोकसङ्ग्रहं। न बुद्धिभेदं जनये दज्ञानां कर्मसङ्गिनां, जोषयेत् सर्वकर्माणि विद्वानुक्त समाचरन्। प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः, अहङ्कारविमूढात्मा कर्ताहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्म विभागयोः, गुणागुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतेर्गुणसम्मूढा सज्जन्ते गुणकर्मसु, तान् कृष्णविदो मन्दान् कृष्णभिन्न विचालयेत्। मयि सर्वाणि कर्माणि
सन्यस्याध्यात्मचेतसा निराशी निर्ममो भूत्वा युद्धस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुतिष्ठन्ति मानवः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वेत्वभ सूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान् चेतसः सदृशं चेष्टते स्वस्य प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषो व्यवस्थितौ तयोर्न वशमागच्छे तो हास्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुण परधर्मा स्वनुष्ठितात् स्वधर्मे निधनं श्रेय परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अन्निच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्री भगवान् उवाच कामयेश क्रोधयेश रजो गुणसमुद्भवा महाशनो महात्पाप्मा विद्येनामिह वैरिणं धूमेनाव्रियते वह्निर्यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा देने तमामृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणः कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनो बुद्धि रस्याधिष्ठानमुच्यते एतर्विमोहात्येष ज्ञानमावृत्य देहिनां तस्मात्त्वं इन्द्रियाण्याद्यो नियम्य भरतर्षभ पापार्णं प्रजहि हेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहु इन्द्रियेभ्य परं मनः मनस्तस्तु परा बुद्धेर् यो बुद्धे परस्तस्तु सः एवं बुद्धे परं बुद्ध्वा संसभ्यात्मानमात्मनः जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओं तत्सदिति श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः।